यो वेदादौ यद् वेदादौ इति अत्र यो वेदादौ स्वरः प्रोक्तः यः परश्च महेश्वरः ये वर्तते। वेदादौ स्वरः प्रोक्तः वेदस्य प्रणवे अकारः यो वेदादौ स्वरः प्रोक्तः इति को आसीत् इत्यादिना निमित्तभूतः परामृष्टः यो देवानां प्रथमं पुरस्ताद् विश्वादिको रुद्रोपचयितः प्रणवाद्या मुने वेदा प्रणवे पर्यवस्थिता। एक स्मृतिरपि वर्तते वेद वेदाध्ययने स्रवन्त्यनो अनोङ्कृतं पूर्वं पुरस्ताच्च विशीर्यते। प्रणवं प्रणवम् अनुच्चार्य तस्मात् प्रणवम् माम् अनीरयित्वा ब्राह्मणा मामीरयित्वा ब्राह्मणा ब्रह्म वदेयुः। एवमपि वर्तते प्रणवः अत्र प्रणवात् प्रणववाच्यः परमेश्वरः कथयति ये माम् अनीरयित्वा वेदपाठं कुर्वन्ति अब्रह्म तत्स्यात्। ये क्वचित् महाभाष्ये भी वर्तते रामसलाई महाभागा। एवं तु ओम इत्युक्त्वा समिति अद्यत्वे तु ओम जी इत्युक्त्वा समिति वदन्ति इति केचित् इति अच्छा ओम इति इत्युक्त्वा समिति आदौ ओम इति अन्ते समिति। शम् इति। तो अत्र अन्तेपि प्रणवः स्रवन्त्यनोकृत अनोङ्कृतं पूर्वं पुरस्ताच्च विशीर्यते। स्वत्र शाखाभेदेन प्रातिशाख्यानुरोधेन एवं व्यवस्थापितं स्यात्, किन्तु आदौ अत्र उपनिषदा तु यो वेदादौ स्वरः प्रोक्तः वेदान्ते च प्रतिष्ठितः। तत्र प्रणवे अस्माकं ये शूलेजुर्वेदे तु प्रणवं पूर्वमुच्चार्य सावित्रीं तदनन्तरं व्याहृदिस्तदनन्तरं ततः सावित्रीम् उच्चार्य वेदाध्ययनमारभेत्। सर्वान्ते कैश्चित् नापि नैव क्रियते, किन्तु अत्र तु पुरस्स्रवन्त्यनोङ्कृतं पूर्वम् अन्यत्र वर्तते नमामनीरयित्वा ब्राह्मणः ब्रह्मवदेयुः अब्रह्म तत्स्यात्। तो अनीरयित्वा इति नाम पूर्वमेव वेद प्रणवस्य उच्चारणं कार्यं, पश्चात् कैश्चित् क्रियते कैश्चित् नैव क्रियते। यः परो वाच्यः तत् इदं परः तत्परः इत्यादौ वाच्ये परपदप्रयोगदर्शनात् स महेश्वरः। यो वेदादौ स्वरः प्रोक्तः वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। समहेश्वरः इत्थं सर्वशब्दजालप्रकृतितया निखिलवाचकोत्कृष्टाकारवाच्यस्य निखिलवाच्योत्कर्षो युक्तः इति औचितीयम् अवलम्ब्याकारवाच्यस्य सर्वेश्वरत्वप्रतिपादको यं मन्त्रो नारायणपर एव पर्यवस्यते। अत एवाग्रे सहस्रशीर्षं देवम् इत्यारभ्य नारायणस्यैव महिमा वर्णनं दृश्यते इति पूर्वपक्षः। तस्माद् अत्र परमेश्वरस्य उपास्यत्वनिर्णयो न युक्त इत्याशङ्कायां मनसि निधाय उपक्रमादिभिः तथा निर्णयस्य युक्तत्वम् उपपादयितुं वक्रवदे अत्र खलु इति उपक्रमस्य तावदीशश्रुत्या परमेश्वरविषयत्वम् उपपादयति उपक्रम इति। अनन्तरसन्दर्भस्यापि तमेव परमेश्वरम् ईशशब्देन उपक्रान्तं सर्वनाम्नः परामृश्य परमेश्वरविषयत्वं विषयत्वम् इत्याह। ततश्च निमित्तभूतः परामृष्ट इति अस्य अयमभिप्रायः यत शब्द योगेन अनुवाद्यतया प्रतीयमानस्यापि अनिवाद्यतया प्रतीयमानस्य अनुवाद्यतया प्रतीयमानस्यापि अनुवाद्यतया प्रतीयमानस्यापि हिरण्यगर्भजनयित्रित्वस्य नारायणात् ब्रह्मा जायत इति न पुरोवादः। इह अनूद्यमानस्य रुद्रशब्दवाच्य परमेश्वरगत हिरण्यगर्भजनयित्रित्वस्य ततः प्राप्त्यभावात् न हि अनूद्यमानार्थ प्रापकस्य पुरोवादत्वं कल्पयितुं युक्तम्। इ पुरोवादः किं भवति रामचन्द्रमहाभाग? पुरोवादः परिवादः पुरोवादत्वम् असकृत्
अस्य उल्लेखः जातः। पुरोवादः कस्मिंश्चित् ये कोशे वा अन्विष्यतां पुरोवादः। निमित्तभूतः परामृष्टः। तो त्रिपाठी पुरोवादः अस्य कोशे अन्विष्यतां किं भवति? न प्राप्तम्। इह अनूद्यमानस्य रुद्रशब्दवाच्यपरमेश्वरगते हिरण्यगर्भजनयित्रित्वस्य ततः प्राप्त्यभावात् न हि अनुद्यमान अर्थप्रापकस्य पुरोवादत्वं कल्पयितुं युक्तं। पुरोवादः यत् पुरा एव प्रतिपादितम् एवमेव अर्थस्य ऊहितुं शक्यते। पुरोवाद नाम यः पूर्वमेव कैश्चित् प्रतिपादितम्। न तु न हि अनुद्यमानार्थप्रापकस्य पुरोवादत्वं कल्पयितुं युक्तं। तथा सति यदाग्नेयो अष्टाकपालो निर्वपति य एवं विद्वान् साम्नास्तुवीत इत्यादिनापि यत्किञ्चित् पुरोवादकल्पना तदनुवादकत्वाभ्युपगमापत्तेः। नारायणे रुद्रपदस्य लक्षणया नारायणात् ब्रह्मा जायते इत्यस्य प्रापकत्वम् उपपद्यत इति चेत् न अन्योन्याश्रयापत्तेः। क्वचित् ब्रह्मणः शताध्वानीय ब्राह्मणे ब्रह्मणः ललाटात् रुद्रोत्पत्तिः इति अप्रसिद्धम्। तो नारायण शब्दे नारायणे लक्षण सिद्धो नारायणात् रुद्रोदुपत्तिः रुद्रात् नारायणोपत्तिः इत्यादि तत्र अन्योन्याश्रयः कदाचित् भवेत्। रुद्रशब्दस्य नारायणे लक्षण सिद्धौ हि तस्य प्रापकतो उपपत्या प्रापकत्व उपपत्या अस्य अनुवादत्वं सिद्ध्यति। सिद्धे च तदनुवादत्वे लक्षणाकल्पना कल्पनम् इति। तस्माद् अनुगुणपुरोवाद संभवे अस्य य एवं विद्वान् साम्नास्तुवीत इति अनुवादरूपत्वम् एव संभवेत्। तो पुरोवाद इति अस्य पूर्वं यद् उक्तं तस्य पुनः पुरोवादः अस्य अनुगुणपुरोवादः कोशे प्राप्तं न वा? स्वामी जी शब्दकल्पद्रुमे लिखति व्यवहारे राजादि समीपे प्रागा वेदनं यथा पूर्ववादं परित्यज्य यो अन्यमालम्बते पुनः पदसंक्रमणाज्ञेयो हीनवादी स वै नरः। अच्छा, हीनवय्यः पुरा यत् राज्ञादीनां पुरतः यत् प्रतिज्ञापितं तं विहाय येन अन्यत् किमपि उक्तं तो राजवीय पुरा यत् प्रोक्तं तच्च प्रमाणीक्रियते। तत् पुरा यत् प्रोक्तं तत् पुरोवादः। शोभनं न द्वयोः संभवति तु द्वयोरपि तत्कारणत्वं निमित्तोपादानभावेन इति एतदभिप्रायेणैव एतदधिकरणारम्भभाष्येऽपि हिरण्यगर्भोपादानस्य इति नारायणो विशेषितः। यो देवानाम् इति यो देवानां प्रथमः बभूव रुद्रो महर्षि यो देवानाम् अधिपतिः रुद्रो इति मन्त्रानन्तरं मामनातो यस्मात् परतरं नापरमस्ति किञ्चित् इति मन्त्रः। परमस्ति किञ्चित् नापरम् इति मन्त्रः तस्य शिवविषयत्वं तस्मात् परतरं नास्ति नापरं च परात्मनः न ज्यायोस्ति स येष ततः परेणनाकं न चाणीयो नमस्तस्मै स्वयं भवे येनेदमखिलं व्याप्तं यन्मया मूर्तय स्मृता तस्मै शिवाय महते नमः सूक्ष्माक्षरा मन इति आश्वलायने स्पष्टीकृतम्। तदनन्तरं नगरमणा न प्रजया धनेन वेदान्तविज्ञानसुनिश्चिताः इति मन्त्रद्वयम् आम्नायते। आदौ
तस्मै शिवाय महते नमः सूक्ष्माक्षरात्मना इति लिखित्वा तदनन्तरं न कर्मणा न प्रयाधने त्यागे नैके यमृत्वमानशो इति द्वितीय वेदांत विज्ञान सुनिश्चितार्था संन्यास योगादित शुद्ध सत्वा परामृता परिमुच्यन्ते सर्वे हि मंत्रद्वयम् आम्नायते तदवर्णित परमेश्वर प्राप्ति उपायतया उपाय तदुपासन उपासना विधि आकांक्षानुकूलतया परमेश्वर प्राप्तेः महाफलत्व प्रतिपादकम् इति दर्शयति स एव इति नाकस्सुखैकरूपं परमाकाशात्मक उमापतिराद्यं स्थानं तं परेण तस्योपरि भूमौ या गुहा परमेश्वरस्य दिव्यमन्दिरं तत्र निहितं सन्निहितम् इति प्राप्तेः स्थानमुक्तं पूर्वमन्त्रे तस्य स्थानस्य मुक्तप्राप्तत्वमुत्तरमन्त्रेण विवृतं युक्त तस्य स्थानस्य मुक्तप्राप्तस्य च मुक्तेभ्यः तत्र मुक्तिः येषां मते विमुक्तिः बहुविधा भवति सायुज्य सामीप्य सार्ष्टि सालोक्य सालोक्य सार्ष्टि सायुज्य सारूप्य सामीप्यादि तत्र एभ्यः ईदृशेभ्यः मुक्तेभ्यः यत् स्थानं प्राप्यते तस्य नाम मुक्तप्राप्तः मुक्तप्राप्ति प्राप्तौ प्राप्यत्वम् उत्तरं मन्त्रेण विवृतं वेदांत विज्ञान सुनिश्चितार्था इति मन्त्रेण तत्र संन्यास योगात् यते शुद्ध सत्वा इति विवरणं त्यक्त पर कर्म फलानुष्ठायिनां यदि शब्दो अत्र न चतुर्थाश्रम परः गृहस्थादीनां अपि उपासनाधिकारात् किन्तु ये निर्जितेन्द्रियग्रामा यतिनो यतयश्चतः अत्र यतिः इति अस्य नैरुक्तिको अर्थः यतयः यतमानसाः यतेन्द्रियाः इत्यादिवत् एव यतिः इति पदं संयतेन्द्रियेषु एव रूढि तो अत्र चतुर्थाश्रमिणः यतयः इति अत्र यतिशब्देन संन्यासयोगात् यतयः शुद्धसत्त्वा तो संन्यासात् योगात् संन्यासं ज्ञानं संन्यासलक्षणम् इति अन्वये इति किं याचितवर्णनन्यायेन संन्यासं परिभाष्य संन्यासः नाम ज्ञानं तो ज्ञानयोगेन सांख्ययोगाभ्यां यः ते किं कुर्वन्ति परमं स्थानं प्राप्नुवन्ति परामृता परिमुच्यन्ते सर्वे परामृताः तत्र अत्यन्तिकीं प्रलयं मोक्षरूप ज्ञानेन प्राप्नुवन्ति भजन्ते तो यति इति पदेन ये गृहस्थादयः तेषु अपि यति शब्दः रूढि यथा महाशाला महागृहस्था ते सर्वे कृतयुगादो वेदान्ते महावाक्ये वा अधिकृताः आसन् इदानीं न सन्ति एवमेव अस्मिन् प्रसंगे यतयः अपि केवलम् अर्थतः तत्र तत् किं भवति शब्दगत्या अर्थगत्या एव यतयः अत्र स्वीकृता न तु चतुर्थाश्रमित्वविपेक्षया यद्वेदादौ सुरः प्रोक्त्वा वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः इति मन्त्रस्य न तावद् उपक्रमानुरोधेन नारायण विषयता अर्थवर्णनम् ईशरुद्रामृतश्रुतिभिस्तस्य शिवविषयत्वेन व्यवस्थितत्वात् अच्छा यद्वेदादौ सुरः प्रोक्ता तत्र वेदस्य अत्र एकः वरः विवर्तते श्रीवैष्णवादि संप्रदाये प्रणवार्थः मकारकोटो ईश्वर प्रवेशानंगीकारः अकारः विष्णुरित्याहु उकारः जीव उच्यते उकारः किं मकाराश्च तयोदासः एवं प्रणवार्थः वैष्णवागमेषु एवं विधा क्रियते तो तत् अथर्वणश्रुतिः अन्याश्च श्रुतयः श्रुतीनाम् अत्र व्याकोपः भवति तस्य उपक्रमोपसंहारः जातं महाज्ञेयं नारायणं तस्योपद्रवसंहारेण ऐक्यरूप्य अवगत शिवविषयत्वान् अनुरोधेन उत्पत्तिशिष्टोपास्य रोधेन च परिशेषात् पद्मकोशपुरीकाशम् इत्यादिलिङ्गात् महाज्ञेयम् इति विशेषणसामर्थ्यात् च उपासकविषयत्वपर्यवसानात् उपासक अत्र कः नारायणः नापि अस्मिन्नेव मन्त्रे
विधेयानुरोधेन यः परः परमेश्वर इति विधेय समर्वगस्य महेश्वरपदस्य श्रुतिस्मृत्यविधानकोशलोकप्रसिद्धिभिः शिवाः असाधारणत्वात् नापि अनुवादानुरोधेन अनुवाद्यभागस्य विधान्तरेण अपि अर्थोत्प्रेक्षण संभवेन अव्यवस्थितार्थत्वात् तथा हि अग्निमीळे पुरोहितं योनिस्समुद्रो बन्धुः समानं वरम् इत्येषु कृतानाम् अकार उकार मकाराणां वेदः वेदमध्यान्तत्व प्रसिद्धे एकार ओकारो वेदादो स्वरप्रोक्तः अस्य अर्थः कैश्चित् एवमेव क्रियते यो वेदांत स्वर प्रोक्ता अकारः आदौ योनिस्समुद्रो बन्धुः तत्र उकारः समुद्रो उकारः समानं वा इति मकारः मकारः अकार उकार मकार आदौ मध्ये अवसाने भागवती वर्तते यस् आदिमध्यावसानेषु हरि सर्वत्र गीयते। ये पंडित जी निर्गत मधुसूदन सरस्वती जी मधुसूदन शास्त्री जी गद्य भागवती भागवतस्य बहु प्रसिद्धा वक्ता वर्तते। आदिमध्यावसानेषु हरिः सर्वत्र गीयते ये ये श्लोकः स्मर्यते केनचित् वेदादिमध्यान्तवर्णत्वप्रसिद्ध एकारो वेदादौ स्वरप्रोक्तः इत्यन्यस्य अन्यस्वरत्वस्य तस्य प्रकृतिलीनस्य प्रकृतिर्विष्णुः वासुदेवः पराप्रकृतिरिति श्रवणात् तस्मिन् लीनस्य य वाच्यवाचक भावेन अभेदं प्राप्तस्य प्रकृतिलीनः वाच्यवाचकयोरभेदो न अत्यन्तं विद्यते क्वचित् इति वायुक्तेः। ये वाच्यवाचक भेदयोः यदि भेद अत्यन्तं भेदे सति अभेदः अत्यन्त अभेदे सति अपि अग्निदाः अग्नि उच्चारणेन मुग्धाः भविष्यति। अत्यन्त भेदः अपि क्वचित् अत्यन्त भेदः अपि क्वचित् न विद्यते। वाच्यवाचकयोः भेदो नात्यन्तं विद्यते क्वचित् अत्यंत भेदः अपि नास्ति और अत्यंत भेदः अपि नास्ति। अत्यंत भेदः भवति परादशायाम् अत्यंत भेदः भवति वैखर्यां वैखर्यां वाच्यवाचकयोः बहुपार्थक्यं सर्वेभ्यः अनुभूयते। तस्मिन् लीनस्य वाच्यवाचक वाच्यकभावेन अभेदं प्राप्तस्य वाच्यवाचकयोर्भेदो नात्यन्तं विद्यते तस्य वेदान्तभागपाठगमित अभ्यर्हित भावाकारवाच्यस्य प्रकृतिरूपस्य विष्णोः यः विष्णोः प्रकृतिलीनस्य विष्णोः परप्रधानभूतः प्रकृतिस्त्वं पुमान् रुद्रस्त्वयि तद्वीर्यं माहितम् एवं स्वनाभिपङ्कजात् जातः पंचवक्त्रः पितामह इत्यादिषु विष्णुरूपां प्रकृतिं प्रति पुरुषत्वेन प्रसिद्धस्य परमहेश्वर इति किं वर्तते स्पष्टं न प्रतीति तापन मंत्र तापनीय मंत्रार्थम उत्प्रेक्षितुं शक्यते तावन् मंत्रार्थः उत्प्रेक्षितुं शक्यते। अथ अस्य मंत्रस्य यजुर्वेदपठितत्वात् वेदोत्र यजुर्वेदः तस्यादौ पठितः स्वरः इकार इकेत्वा स एव तदन्ते प्रतिष्ठितः एव तपति इति लक्ष्मीः तत्र श्रीरभवद्देवी कमलायतलोचना इत्युपक्रम्य मूलप्रकृतिरव्यया इति कौर्मे प्रयोगात् वाच्यवाचकभेदेन लग्नस्य दीर्घभावं प्राप्तस्य इति यावत्। ईकारः लक्ष्मीवाचकत्वात् तस्य परः पंचमी विशेषी षष्ठिः तस्माद्य उत्तरौ वर्णः समहेश्वरः उकारवाच्यो महेश्वर इति उक्तं भवति इत्यपि उत्प्रेक्षितुं शक्यते। उत्प्रेक्षायाः केवलं वैकल्पिको अर्थः उत्प्रेक्षायां भवति। कथं रामस्वामी महाभाग वैदिकेषु अर्थान्तर ऊहा नैव भवितव्यं न भवितव्यम्। पुराणादिषु काव्यनाटकादौ तत्र कवेः बहुज्ञत्वज्ञापनाय क्वचित् भवेदपि
इति उत्प्रेक्षितुं शक्यते अकारवाच्यो महेश्वरः इति तदर्थोत्प्रेक्षायाम् अपि शिव एव तदर्थः इति वक्तुं शक्यते। प्रणवस्य हि अकारो न प्रकृतिः अकारो वै सर्वा वाक् इति श्रुतेः ओंकारेण सर्वा वाक् सन्तृण्णा। यथा शंकुना पर्णं सन्तृण्णम् एवमेव अकारेण सर्वा वाक् सन्तृण्णा इति श्रुतिः वर्तते। इतः अग्रे श्वः विचारयिष्यामः। द्वादशाम्ब किरणात्मनोरवे द्वादशाम्ब किरणात्मनोरवे मातृवन्यविदिते त्वदम्बरे मातृवन्निविदे त्वम्बरे विश्वमेत्य सहसा मरीचयो विश्वमेत्य सहसा मरीचयो अश्नन्ति चिन्मुकुरबिम्बितं जगत्। अश्नन्ति चिन्मुकुरबिम्बितं जगत्। तत्र बिम्ब प्रतिबिम्ब इत्यादीनाम् उदाहरणं भवति। प्रतिबिम्बः बिम्बे प्रविलीयते। एवं भगवती बिम्बाकारा भगवती यत् मरीचि द्वादश मरीचि इत्यादि रूपेण प्रतिबिम्ब भावं प्राप्नोति। जगत् स्वस्मिन् दर्पण नगरवत् स्वस्मिन् स्वस्मिन् स्वसंविदे स्वसंवित्कारे संविद स्पन्दे स्फुरत्तायां जगतः स्फुरणा भवति। तत् स्वयं प्रतिबिम्ब प्रहाणे स्वयं बिम्बे प्रतिबिम्बः बिम्बे प्रविलीयते इत्येवस्य अशनम् अर्थात आत्मसात्करणम्। बाह्यमीश्वरि विना सुदर्पणो बाह्यमीश्वरि विना सुदर्पणो बिम्बमे तदनुकारिणी तनोः बिम्बमे तदनुकारिणी तनुः व्याप्ततामुपेयुषी त्वदम्बरे व्याप्ततामुपेयुषी त्वदम्बरे युक्तिमर्हति न बिम्बबाह्यताम्। युक्तिमर्हति न बिम्बबाह्यताम्। युक्तिः बाह्यबिम्बं दर्पणं विना प्रतिबिम्बं नार्पयति। बाह्यम् ईश्वरी बाह्य सुदर्पणं विना एतद् अनुकारिणी तनुः तनु तत्र अनुकारः भवति आनुरूप्यं भवति और तत्र व्याप्तताम् उपेयुषी तदम्बरे युक्तिमर्हति न बिम्बबाह्यताम्। यः एतद् बिम्बं तदनुकारिणी तनुः बिम्बाकारतां यत्किमपि वर्तते तस्य बहिर्भूतं दर्पण विमर्शदर्पणे यद् बहिर्भूतं बहिरिव प्रस्फुरति स्फुरति तो तत्र व्याप्ततां तदम्बरे व्याप्ततां उपेयुषीः व्याप्ततां प्राप्तुं अभिलषन् या युक्तिः अर्थात उपेयुषी तनुबिम्बग्राह्यतां युक्तिं नारहति इति पदयोजना एवं कृतं। न बिम्बग्राह्यतां तनुबिम्ब पाह्यतां युक्तिं नारहति। तो हे अस्य पदसंगति एवमेव भवति। इदानीं दर्पणादि प्रतिबिम्बग्राहक वस्तुं विना कदाचित् प्रतिबिम्बग्रहणं शक्यं नास्ति। तत्र प्रतिबिम्बः प्रतिबिम्बग्रहणं शक्यं नास्ति। यथा तत्रैव तथैव बिम्बं विना प्रतिबिम्बस्य संभावनापि शक्यसमर्थतया नास्ति। बिम्बप्रतिबिम्बतारतम्ये बिम्ब स्यात् दर्पणं स्यात् यस्मिन् प्रतिबिम्ब्यते और तत्र प्रतिबिम्बः स्यात्। शक्यसमर्थनया नास्ति इति तथ्यद्वय विषये चिरप्रचलिते अपूर्वं किमपि विज्ञापनाय पद्यान्तरम् आरभते। हे ईश्वरी ऐश्वर्यशालिनी अच्छजातम् ईशन सामर्थ्यं विना ईश्वरी ईश्वरो वा अर्थक्रियाकारित्वाय नोपकल्पिष्यत। ईशन क्रिया सामर्थ्यं भवति स्वतन्त्रा विश्वसिद्धि हेतुः स च विश्वः अनुरूप नाना ग्राह्यग्राहक भेदा। तत्र ग्राह्यग्राहक तारतम्ये
तत्र ग्रहणक्रिया ग्राहकक्रिया ज्ञानेच्छा क्रिया इत्यादि विधौ ईशन सामर्थ्यं तत्र यत् भवति तत्र अस्य विना ईश्वरत्वं या ईश्वरी वा न संभवति ऐश्वर्यं न संभवति तस्मात् सामर्थ्येन शालते शोभते तत्संवतने रूपम शाले ऐश्वर्यशाली ऐश्वर्यशालिन्याः भगवत्याः यद्रूपं सुदर्पणशब्दो अन्येषामपि सुदर्पणं तत्र सुदर्पणः दर्पणवत् कैश्चित् वारी जले खड्गे तैले रत्न भित्ति कुड्यादिषु प्रतिबिम्ब भवति तत् प्रतिबिम्बग्रहणशीलानाम् उपलक्षणं सुदर्पणं केवलं दर्पणसदृशं खड्गादौ यत्र प्रतिबिम्बम् अवलोक्यते बाह्यं बिम्बं हित्वा वारिमुकुरख खड्गादर्शादयः प्रतिबिम्बं नर्पयन्ति सर्ववादिप्रतिपन्नः पन्थः असदिबिम्बे जले वा मुकुरे वा खड्गे वा तत्र आदर्शादौ वा तत्र प्रतिबिम्बत्वं न संभवति किन्तु याकाशे व्याप्तिं प्राप्तवती चिदाकाशव्यापिनी चिद्रूपा ते तनु भगवत्याः चिदाकारतया चित्ते तनोः या हि पूर्वोक्तनियमम् अनुकरोति तत्शीला चिदाकाशे व्यापकभावेन चिद्रूपं शरीरं गृह्णति त्वं पूर्वोक्तनियमं नाङ्गीकुरुते तर्हि तन्त्रसारे तत्र बिम्बः भवति स्वतन्त्रः प्रतिबिम्बः भवति परतन्त्रः और तत्र विमर्शमुकुरे विमर्श तत्र प्रतिबिम्बनं विना एव प्रतिबिम्बः भवति दर्पणं विना एव प्रतिबिम्बत्वं भवति मुकुरनगरवत् इति तु दृष्टान्तमात्रम् बाह्यबिम्बसत्त्वे एव प्रतिबिम्बानि ग्रहीतुं शक्यन्त इति तथ्यं शैवशाक्तदर्शने अन्यत्रापि तत्र बिम्बस्य असद्भावे प्रतिबिम्बं ग्रहीतुं न शक्यन्ते शक्तिः विषये अप्रतिहतगत्या स्वीक्रियते समाद्रियते अनुवेलं प्रयुज्यत इति प्रतिबिम्बाय बिम्बापेक्षा अकिंचितकरी प्रतीयते यद्यपि शैवशाक्तदर्शने साधारणतया अपि बिम्बे असति प्रतिबिम्बः क्व निपतिष्यति तन्न संभवति किन्तु शक्तिविषये अप्रतिहतगत्या स्वीक्रियते समाद्रियते अनुवेलं प्रयुज्यते इति प्रतिबिम्बाय बिम्बापेक्षा अकिंचितकरी प्रतीयते अत एव उक्तं निरुपादान संभारम् अभित्तावेव तन्वते जगच्चित्रं नमस्तस्मै कलाश्लाघ्यायशूलिने निरुपादान संभारम् अभित्तावेव कल्प्यते स्वविमर्शभित्तौ निरुपादान संगे अत्र योगिभिः यथा स्वयोगबलेन किं निर्मातुं शक्यते तत्र संकल्पेन यत् विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतम् दर्पणे तु नगर बहिष्ठः नगरी दर्पणे प्रतिबिम्बते तत्र बिंब प्रतिबिंब न्यायः बहिः स्थिता नगरी बहिः स्थितः गजः और दर्पणे अभ्यन्तरे प्रतिबिंबितः गज प्रतिबिंबः तो तत्र प्रतिबिंबाय बिंबापेक्षा अकिंचित गई अत्र तु विमर्श पक्षे अत्र तु शक्ति विषये अप्रतिहतगत्या स्वीक्रियते समाद्रियते अनुवेलं प्रयुज्यते तत्र प्रतिबिंबाय बिंबापेक्षा न भवति अकिंचित करी निरुपादान संभारम अभित्तावेव तन्वते भित्ति तत्र स्वस्मिन् स्वात्मस्वभित्तौ कलयति धरिणी मा शिवान्तं जगदया तो तत्र भित्तिः इति युक्ते केवलं तत्र भित्तिः केवलं नाममात्रं भवति भित्तिः नाम केवलं यथा शून्य भित्तौ किमपि चित्रितुं न शक्यते स्वस्मिन् स्वात्म स्वभित्तौ
कलयति धरणीमा शिवान्तं जगदया इति उक्त्या स्वस्मिन्नेव तत्र भित्तिः नामतः भवति निरुपादान संभारम अभित्तावैव। उपादानं मृत्तिका ये घटादि निर्माणाय यथा किं भवति मृत्तिका उपादानम् आदीयते कुलालादिभिः तद्वत् परमेश्वर एव स्वयं तत्र भिन्न निमित्तोपादानतया यद्वा निरूपादान निरूपादानं भवति योगिनः संकल्पे नैव योगिनः यथा विश्वामित्रेण त्रिशङ्कोः स्वशिष्याय त्रिशङ्कोः कृते अपरं स्वर्गं निर्मितं तस्य कृते किमपि तेन अमृतपाषाणादि आयोजनं न कृतं संकल्पेनैव तत्र निरुपादान संभारम अभित्तावैव तन्वते जगच्चित्रं नमस्तस्मै कलाश्लाघ्याय शूलिनी कलाया कला यस्य द्वितीयायाः कला यस्य उत्तमाङ्गम् अलङ्कुरुते तादृशाय शूलिने यद्वा कलाश्लाघ्याय कला भवति यत्र कश्चित् कौशलं कला भवति कौशलं महत् कौशलम् एतत् एक कवित्वम भी वर्तते शून्य भीति केशव कहीं न जात का कहिए लकी माया अतिशय विचित्र तव समझ मन ही मन रहिए शून्य भीति पर लिखा चितेरे शून्य भित्तौ चित्र रचनादिकम कश्चित् महत् ये कश्चित् कलावान् स्यात् तेनैव तस्य परमेश्वरस्य श्लाघ्या कला यस्य भवति शूलिनः तस्मै नमः। तो मानाधीनां मय सिद्धि तंत्रांतर प्रसिद्ध प्रसिद्ध नीतिं समर्थयन् बाह्यबिंब सत्ते प्रतिबिंब सत्ता इति मतं निर्मूलयति दृढयति। अस्य कृते अस्ति बाह्यम् इति तत् प्रथेत चेत् अस्ति बाह्यमिति तत् प्रथेत चेत् तादृश प्रधन गर्भितं हि तत् तादृश प्रथनगर्भितं हि तत् न प्रवेदयति निष्प्रमाणकम् न प्रवेदयति निष्प्रमाणकम् मानमं खलु साधयेत् प्रथाम् मानमं खलु साधयेत् प्रथाम्। यदि बाह्यप्रदां सति बिंबे सति एव प्रतिबिंबः अन्यथा न संभवति इति कस्यचित् प्रतिज्ञा स्यात् चेत् तो तादृश पतन गर्भितं हि तत् भवति बिंबः न प्रवेदयति निष्तत्र मानाधीनां व्यसि तथा उक्तं व्याख्यातेन न प्रवेदयति निष्प तत्र प्रमाणं किं केवल प्रतिज्ञा मात्रेणैव वस्तुतेन भवति लक्षणप्रमाणाभ्यां भवति तो लक्षणप्रमाणाभ्याम् एवमेव सिद्ध्यति यत् वेदेन यत् बिंबे सति एव प्रतिबिंबः भवति और सति मुगुरादीनां व्यवधाने तो यह स्वयमेव स्वात्मानं प्रतिबिंबित्वेन अप्रतिहत संकल्पत्वात् बिंब प्रतिबिंब तारतम्येन स्वयं स्वात्मानं विभजति परमेश्वरः तत् कथं सुसंगतम् इति अस्मादग्रे विचारिष्यते श्वः अध्येष्यामः श्वः विचारयिष्यामः। ओम नमो अहं पदार्थाय लोको हेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंदघनस्मा परमार्थावासने प्रणम्यन्ते स्वामी चरणा नम्यन्ते स्वामी चरणा। ये अष्टमी श्वः कदानीं पर्यन्तं वर्तते सूर्यास्त पर्यन्तम् एव वर्तते। श्वः सम्पूर्णं वर्तते सूर्यास्त पर्यन्तम्। अद्य समारब्धः किं सार्धसप्तवादने अद्य सार्धसप्तवादनकालतः। अच्छा जी रामसलाही जी कुत्र सन्ति रामसलाही महोदय अत्रैव इति दिल्ल्यामेव।